सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्री गुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकचत्वारिंशोऽध्यायः। श्रीशुक उवाच स्तुवतस्तस्य भगवान् दर्शयित्वा जले वपुः भूयः समाहरत् कृष्णो नटो नाट्यमिवात्मनः। सोऽपि चान्तर्हितं वीक्ष्य जलादुन्मज्य सत्वरः कृत्वा चावश्यकं सर्वं विस्मितो रथमागमत्। तमपृच्छद् ऋषिकेशः किं ते दृष्टमिहाद्भुतं भूमौ वियतितो ये वा तथा त्वां लक्षयामहे। अक्रूर उवाच अद्भुतानि हयावन्ति भूमौ वियति वा जले त्वयि विश्वात्मके तानि किं मे दृष्टं विपश्यतः। यत्राद्भुतानि सर्वाणि भूमौ वियति वा जले तं त्वानुपश्यतो ब्रह्मन् किं मे दृष्टमिहाद्भुतम्। इत्युक्त्वा चोदयामास स्यन्दनं गान्धिनी सुतः मधुरामनयद् रामं कृष्णं चैव दिनात्यये। मार्गे ग्रामजना राजन् तत्र तत्रोपसङ्गताः वसुदेवसुतौ वीक्ष्य प्रीता दृष्टिं न चाददुः। तावद्व्रजौकसस्तत्र नन्दगोपादयो घ्रतः पुरोपवनमासाद्य प्रतीक्षन्तोऽवतस्थिरे। तान् समेत्याग भगवान् अक्रूरं जगदीश्वरः गृहीत्वा पाणिना पाणिं प्रश्रितं प्रहसन्निव। भवान् प्रविशतामग्रे सह यानः पुरीं गृहं वयं त्विहावमुच्याथ ततो द्रक्ष्यामहे पुरीम्। अक्रूर उवाच नाहं भवद्भ्यां रहितः प्रवेक्ष्ये मथुरां प्रभो त्यक्तुं नार्हसि मां नाथ भक्तं ते भक्तवत्सल। आगच्छयामगेहान्नः सनातान् कुर्वतोक्षज सहाग्रज सगोपालैः सुहृद्भिश्च सुहृत्तम। पुनीः पादरजसा गृहान्नो गृहमेदिनां यच्चौचेनानुतृप्यन्ति पितरः साग्नयः सुराः। अवनिज्याङ्घ्रियुगलम् आसीत् श्लोक्यो बलिर्महान् ऐश्वर्यमतुलं लेभे गतिं चैकान्तिनां तु या। आपस्ते आङ्घ्र्यवने जन्यः त्रीन् लोकान् चुचयो पुनन् शिरसा दत्तया शर्वः स्वर्याता सगरात्मजाः। देवदेव जगन्नाथ पुण्यश्रवण कीर्तन यदुत्तमोत्तमश्लोक नारायण नमोऽस्तु ते। श्री भगवान् उवाच आयास्ये भवतो गेहम् अहमार्य समन्वितः यदुच्चक्रदृहं हत्वा वितरिष्ये सुहृत्प्रियम्। श्रीशुक उवाच एवमुक्तो भगवता सोऽक्रूरो विमना इव पुरीं प्रविष्ट कंसाय कर्मावेद्य गृहं ययौ। अतापराह्ने भगवान् कृष्णसङ्कर्षणान्वितः मथुरां प्राविशद् गोपैः दिदृक्षुः परिवारितः। ददर्श तां स्फाटिकतुङ्गगोपुरद्वारां बृहद्हेमकपाटतोरणां ताम्रारकोष्ठां परिकाधुरासदाम् उद्यानरम्योपवनोपशोभितां सौवर्णशृङ्गाटकहर्म्यनिष्कुटैः श्रेणीसभाभिर्भवनैरुपस्कृतां वैधूर्यवज्रामलनीलविद्रुमैः मुक्ताहरिद्भिर्वलभिषु वेदिषु जुष्टेषु झालामुकरन्ध्रकुट्टिमेषु आविष्टपारावतबर्हिनाधितां संसिक्तरध्यापनमार्गचत्वरां
प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम् आपूर्णकुम्भैर्दधि चन्दनोक्षितैः प्रसूनदीपावलिभिः सपल्लवैः सवृन्दरम्भाक्रमुकैः सकेतुभिः स्वलङ्कृतद्वारगृहां सपट्टिकैः तां सम्प्रविष्टो वसुदेवनन्दनौ वृतौ वयस्यैर्नरदेववर्त्मना द्रष्टुं समीयुस्त्वरिताः पुरस्त्रियो हर्म्यानि चैवारुरुहुर्नृपोत्सुकाः आश्चिद्विपर्यग्धृतवत्सरभूषणा विस्मृत्य चैकं युगलेष्वतापराः कृतैकपत्रश्रवणैकनूपुरा नाङ्क्त्वा द्वितीयं त्वपराश्च लोचनम् अश्नन्त्येकास्तधापास्य सोत्सवा अभ्यज्यमाना अकृतोपमज्जनाः स्वपन्त्य उत्थाय निशम्य निस्वनं प्रपाययन्त्योर्भमपोह्यमातरः मनांसि तासामरविन्दलोचनः प्रगल्भलीलाहसितावलोकनैः जगारमत्तद्विरधेन्द्रविक्रमो दृशां ददच्छरीरमनात्मनोत्सवम् दृष्ट्वा मुहुश्रुतमनुद्रुतचेतसस्तं तत्प्रेक्षणोऽस्मितसुदोक्षणलब्धमानाः आनन्दमूर्तिम् उपगुह्य दृशात्मलब्धं हृष्यत्वचो जहरनन्तमरिन्दमाधिम् प्रासादशिखरारूढाः प्रीत्यत्पुल्लमुकाम्बुजाः अभ्यवर्षन् सौमनस्यैः प्रमदाबलकेशवौ दध्यक्षतैः सोदपात्रैः स्रग्गन्धैरभ्युपायनैः तावानर्चुः प्रतिमुताः तत्र तत्र द्विजातयः ऊचुः पौराहो गोप्यः तपः किमचरन् महत् या एतावनुपश्यन्ति नरलोकमहोत्सवौ रजकं कञ्चिदायान्तं रङ्गकारं गदाग्रजः दृष्ट्वा याचत वासांसि दौतान्यत्युत्तमानि च देह्यावयो समुचितान्यङ्घ वासांसि चार्हतोः भविष्यति परं श्रेयो दातुस्तेनात्र संशयः स याचितो भगवता परिपूर्णेन सर्वतः साक्षेपं ऋषितः प्राह भृत्योर्राज्ञः सुधुर्मदः ईदृशान्येव वासांसि नित्यं गिरिवनेचराः परिदत्त किमुद्वृत्ता राजद्रव्याण्यभीप्सत याताशु बालिशामैवं प्रार्थ्यं यदि जिजीविषा बध्नन्ति घ्नन्ति लुम्पन्ति तृप्तं राजकुलानि वै एवं विकतमानस्य कुपिता देवकी सुतः रजकस्य कराग्रेण शिरः कायादपातयत् तस्यानुजीविनः सर्वे वासः कोशान् विसृज्य वै दुद्रुवो सर्वतो मार्गं वासांसि जगृहेच्छुतः वसित्वात्मप्रिये वस्त्रे कृष्णसङ्कर्षणस्तथा शेषान्यादत्त गोपेभ्यो विसृज्य भुवि कानिचित् ततस्तु वायकः प्रीतः तयोर्वेषमकल्पयत् विचित्रवर्णैश्चैलेयैः आकल्पैरनुरूपतः नानालक्षणवेषाभ्यां कृष्णरामौ विरेजतुः स्वलङ्कृतो बालगजौ पर्वणीवसितेतरो तस्य प्रसन्नो भगवान् प्रादात् सारूप्यमात्मनः श्रियं च परमां लोके बलैश्वर्यस्मृतीन्द्रियं ततः सुधाम्नो भवनं मालाकारस्य जग्मतुः तौ दृष्ट्वा स समुत्थाय ननाम शिरसा भुवि तयोरासनमानीय
पाद्यं चाद्यार्हणादिभिः पूजां सानुगयोश्चक्रे स्रक्ताम्बूलानुलेपनैः प्राहनः सार्थकं जन्म पावितं च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टाह्यागमनेन वां भवन्तौ किल विश्वस्य जगतः कारणं परम् अवतीर्णा विहांशेन क्षेमाय च भवाय च न हि वां विषमा दृष्टिः सुहृदोर्जगदात्मनोः समयो सर्वभूतेषु भजन्तं भजतोरपि तावाज्ञापयतं भृत्यं किमहं करवाणि वां पुंसोऽन्यनुग्रहो ह्येष भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजेन्द्र सुदामा प्रीतमानसः शस्तैः सुगन्धैः कुसुमैः माला विरचिता दधौ ताभिस्वलङ्कृतौ प्रीतौ कृष्णरामौ सहानुगौ प्रणताय प्रपन्नाय ददतोर्वरदौ वरान् सोऽपि वौरेचलां भक्तिं तस्मिन्नेवाखिलात्मनि तद्भक्तेषु च सौहार्दं भूतेषु च दयां पराम् इति तस्मै वरं दत्त्वा श्रियं चान्वयवर्धिनीं बलमायुर्यशः कान्तिं निर्जगाम सहाग्रजः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पुरप्रवेशो नाम एकचत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ 24 श्रीशुक उवाच अत व्रजन् राजपतेन माधवः स्त्रियं गृहीताङ्गविलेपभाजनां विलोक्य कुब्जां युवतीं वराननां पप्रच्छ यान्तीं प्रहसन् रसप्रदः का त्वं वरोर्वेदतुहानुलेपनं कस्याङ्घने वा कथयस्व साधुनः देह्यावयोरङ्गविलेपम् उत्तमं श्रेयस्ततस्तेन चिराद् भविष्यति। सैरन्द्रियुवाच दास्यस्म्यहं सुन्दरकं ससम्मता त्रिवक्रनामाह्यनुलेपकर्मणि मद्भावितं भोजपतेरतिप्रियं विना युवां कोऽन्यतमस्तदर्हति रूपपेशलमाधुर्य हसितालापवीक्षितैः दर्शितात्मा ददौ सान्द्रम् उभयोरनुलेपनं ततस्तावङ्गरागेण स्ववर्णेतरशोभिना सम्प्राप्तपरभाग्येन शुशुभाते अनुरञ्जितौ प्रसन्नो भगवान् कुब्जां त्रिवक्रां रुचिराननां ऋज्वीं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलं पद्भ्यामाक्रम्य प्रपदे त्वयङ्घुल्युत्थानपाणिना प्रगृह्य चुबुक्यध्यात्मम् उदनेन मदच्युतः सा तदर्जुसमानाङ्गी बृहश्रोणिपयोधरा मुकुन्दस्पर्शनात् सद्यो बभूव प्रमदोत्तमा ततो रूपगुणौधार्य सम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मयन्ती जातहृच्छया ये हि वीरगृहं यामो न त्वां त्यक्तुमिहोत्सहे त्वयोन्मतितचित्तायाः प्रसीद पुरुषर्षभ। एवं स्त्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्ष्यानुगानां च प्रहसंस्तामुवाचः येष्यामि ते गृहं सुभ्रुः पुंसामादिविकर्षणं साधितार्तो गृहाणां नः
पान्तान्नां त्वं परायणं विसृज्य माध्व्यावान्यातां व्रजन् मार्गे वनिक्पतैः नानोपायनताम्बूलसृग्गन्धैः साग्रजोऽर्चितः तद्दर्शनस्मरक्षोभाद् आत्मानं नाविदन् स्त्रियः विस्रस्तवासकभरवलयालेख्यमूर्तयः ततः पौरान् पृच्छमानो धनुषस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरैन्द्रमिवाद्भुतं पुरुषैर्बहुभिर्गुप्तम् अर्चितं परमर्धिमत् वार्यमानो नृभिः कृष्णः प्रसह्य धनुरादधे करेण वामेन सलीलमुद्धृतं सज्यं च कृत्वा निमिषेण पश्यतां नृणां विकृष्य प्रबबञ्च मध्यतो यतेक्षदण्डं मदकर्युरुक्रमः धनुषो भज्यमानस्य शब्दः कं रोदसी दिशः पूरयामासयं श्रुत्वा कंसस्तारसम् उपागमत् तद्रक्षिणः सानुचराः कुपिताः तथायिनः ग्रहीतु कामा आववृर्गृह्यतां बध्यताम् इति अथ तान् दुरभिभ्रायान् विलोक्य भलकेशवौ क्रुद्धौ धन्वनादाय शकलेतांश जग्नतुः बलं च कंसप्रहितं हत्वा शालां वुकाततः निष्क्रम्य चेरतृहृष्टो निरीक्ष्य पुरसम्पदः तयोस्तदद्भुतं वीर्यं निशाम्य पुरवासिनः तेजः प्रागल्भ्यं रूपं च मेनिरे विबुधोत्तमौ तयोर्विचरतो स्वैरमादित्योस्तं उपेयिवान् कृष्णरामो वृतौ गोपैः पुरा चकटमीयतुः गोप्यो मुकुन्दविगमे विरगातुराया आशासताशिषरुता मधुपुर्यभुवन् सम्पश्यतां पुरुषभूषणगाद्रलक्ष्मीं हित्वेतरानुभजतश्च कमेयनं श्रीः अवनिग्धाङ्घ्रियुगलौ भुक्त्वा क्षीरोपसेचनम् ऊषुतुस्तां सुखं रात्रिं ज्ञात्वा कंसचिकीर्षितं कंसस्तु धनुषो भङ्गं रक्षिणां स्वबलस्य च वदं निशम्य गोविन्द राम विक्रीडितं परं दीर्घप्रजागरो भीतो दुर्निमित्तानि दुर्मतिः बहून्यचष्टो भयता मृत्योर्दौत्यकराणि च अदर्शनं स्वशिरसः प्रतिरूपे च सत्यपि असत्यपि द्वितीये च द्वैरूप्यं ज्योतिषां तथा छिद्रप्रतीतिश्चायायां प्राणघोषानुपश्रुतिः स्वर्णप्रतीतिर्वृक्षेषु स्वपदानामदर्शनं स्वप्ने प्रेतपरिष्वङ्गः करयानं विषादनं यायान्नलधमाल्येकः तैलाभ्यक्तो दिगम्बरः अन्यानि चेतं भूतानि स्वप्नजागरितानि च पश्यन्मरणसन्द्रस्तो निद्रां लेभेन चिन्तया व्युष्टायां निशिकौरव्यसूर्ये चाद्भ्यः समुत्थिते कारयामास वै कंसो मल्लक्रीडामहोत्सवम् आनर्चुः पुरुषारङ्गं तूर्यभीर्यश्च जग्निरे मञ्चाश्चालङ्कृतास्रग्भिः पताकाचैलतोरणैः तेषु पौरा जानपदा ब्रह्मक्षत्रपुरोगमाः यतोपजोषं विवुषु राजानश्च कृतासनाः कंसः परिवृतो मात्यै राजमञ्च उपाविशत् मण्डलेश्वरमध्यस्थो हृदयेन विधूयता वाद्यमानेषु तूर्येषु मल्लतालोत्तरेषु च मल्लास्वलङ्कृता दृप्ताः सोपाध्याया समाविशन् चाणूरो मुष्टिकः कूटः शलस्तोषल एव च तासेधुरूपस्थानं वल्गुवात्यप्रहर्षिताः
नन्दगोपादयो गोपा भोजराजसमाहुताः निवेदितोपायनास्ते एकस्मिन् मञ्च आविशन्। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे मल्लरङ्गोपवर्णनं नाम द्विचत्वारिंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ त्रिचत्वारिंशोऽध्यायः। श्रीशुक उवाच अथ कृष्णश्च रामश्च कृतशौचौ परन्तप मल्लधुन्दुभिर्निर्घोषं श्रुत्वा द्रष्टुमुपेयतुः रङ्गद्वारं समासाद्य तस्मिन्नागमवस्थितम् अपश्यत् कुवलया पीडं कृष्णोऽम्बष्टप्रचोदितं बद्ध्वा परिकरं शौरिः समुह्य कुटिलालकान् उवाच हस्तिपं वाचा मेघनादगभीरया अम्बष्टाम्बष्टमार्गं नौ देहि अपक्रममाचिरं नो चेत् सकुञ्जरं त्वाद्य नयामि यमसाधनम् एवं निर्भत्सितोऽम्बष्टः कुपितः कोपितं गजं चोदयामास कृष्णाय कालान्तकयमोपमम् करीन्द्रस्तम् अभिद्रुत्य करेण तरसा गृहीत कर्णाद्विगलितः सोमुं निहत्याङ्घ्रिष्वलीयत सङ्क्रुद्धस्तमचक्षाणो घ्राणदृष्टिः स केशवं परामृशत्पुष्करेण स प्रसह्य विनिर्गतः पुच्छे प्रगृह्याति बलं धनुषः पञ्चविंशतिं विचकर्षयता नागं सुपर्ण इव लीलया सपर्यावर्तमानेन सव्यदक्षिणतोऽच्युतः बभ्रामभ्राम्यमानेन गोवत्सेनेव बालकः ततोऽभिमुखमभ्येत्य पाणिनाहत्य वारणं प्राद्रवन् पातयामास स्पृश्यमानः पदे पदे स धावन् क्रीडया भूमौ पतित्वा सहसोत्थितः तं मत्वा पतितं क्रुद्धो दन्ताभ्यां सोहनत्क्षितिं स्वविक्रमे प्रतिहते कुञ्जरेन्द्रोऽध्यमर्षितः चोद्यमानो महामात्रैः कृष्णमभ्यद्रवदृशा तमापतन्तमासाद्य भगवान् मधुसूदनः निगृह्य पाणिना हस्तं पातयामास भूतले पतितस्य पदाक्रम्य मृगेन्द्र इव लीलया दन्तमुत्पाट्य तेनेभम् अस्थिपांश्चाहनद्हरिः मृतकं त्विभमुत्सृज्य दन्तपाणि समाविशत् अंसन्यस्तद्विषाणो अशृङ्मदबिन्दुभिरङ्गितः विरूढस्वेदकनिका वदनाम्बुरुहो बभौ वृतौ गोपैः कतिपयैः बलदेव जनार्दनौ रङ्गं विविशतु राजन् गजदन्तवरायुधौ मल्लानामशनिर्नृणां नरवरस्त्रीणां स्मरो मूर्तिमान् गोपानां स्वजनो सतां क्षितिभुजां शास्ता स्वपित्रो शिशुः मृत्युर्भोजपतेर्विराडविदुषां तत्त्वं परं योगिनां वृष्णीनां परदेवतेति विदितो रङ्गं गतः साग्रजः हतं कुवलया पीडं दृष्ट्वा तावपि दुर्जयो कंसो मनस्व्यपि तथा वृषमुद्विविजे नृप तौरेजतो रङ्गगतो महाभुजौ विचित्रवेषाभरणस्रगम्बरौ यथा नटा उत्तमवेषधारिणो मनः क्षिपन्तौ प्रभया निरीक्ष्यता उत्तमपूरुषौ जना मञ्चस्थिता नागरराष्ट्रका नृप प्रहर्षवेगोत्कलिते क्षणाननाः पपूर्णतृप्ता नयनैस्तधाननं
पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां श्लिष्यन्त इव बाहुभिः ऊचुः परस्परं ते वै यथा दृष्टं यथा श्रुतं तद्रूपगुणमाधुर्यप्रागल्भ्य स्मारिता इव एतौ भगवतः साक्षात् हरेर्नारायणस्य हि अवतीर्णा विहांशेन वसुदेवस्य वेश्मनि एष वै किल देवक्यां जातो नीतश्च गोकुलं कालम् एतं वसन् गूढो ववृद्धे नन्दवेश्मनि पूतनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनौ गुह्यककेशी धेनुकोऽन्य च तद्विधाः गावः सपाला एतेन दावाग्निः परिमोचिताः कालियोधं इतः सर्पः इन्द्रश्च विमदकृतः सप्ताहम् एकहस्तेन धृतोऽध्रिप्रवरो मुना वर्षवाधाशनिभ्यश्च परित्रातं च गोकुलं गोप्योऽस्य नित्यमुदितहसितप्रेक्षणं मुखं पश्यन्त्यो विविधांस्तापान् स्तरन्ति स्माश्रमं मुधा वदन्त्यनेन वंशोऽयं यदोऽसु बहुविश्रुतः श्रियं यशो महत्त्वं च लप्स्यते परिरक्षितः अयं चास्याग्रजः श्रीमान् रामः कमललोचनः प्रलम्बो निगतो येन वत्सको ये बखादयः जनेष्वेवं ब्रुवाणेषु तूर्येषु निनदत्सु च कृष्णरामौ समाभाष्य चाणूरो वाक्यमब्रवीत् हे नन्दसूनो हे राम भवन्तौ वीरसम्मतौ नियुद्धकुशलौ श्रुत्वा राज्ञाहूतौ दिदृक्षुणा प्रियं राज्ञः प्रकुर्वन्त्यः श्रेयो विन्दन्ति वै प्रजाः मनसा कर्मणा वाचा विपरीतमतोऽन्यथा नित्यं प्रमुदिता गोपा वत्सपाला यथा स्फुटं वनेषु मल्लयुद्धेन क्रीडन्तश्चारयन्ति गाः तस्माद् राज्ञः प्रियं यूयं वयं च करवामहे भूतानि नः प्रसीदन्ति सर्वभूतमयो नृपः तन्निशम्याब्रवीत् कृष्णो देशकालोचितं वचः नियुद्धमात्मनो भीष्टं मन्यमानोऽभिनन्द्य च प्रजाभोजपतेरस्य वयं चापि वनेचराः करवाम प्रियं नित्यं तन्नः परमनुग्रहः बाला वयं तुल्यबलैः क्रीडिष्यामो यथोचितं भवेन्नियुद्धं माधर्मः स्पृशेन्मल्लसभासदः चाणूरौवाच न बालो न किशोरस्त्वं बलश्च बलिनाम्बरः लीलयेबो हतो येन सहस्रद्विपसत्वभृत् तस्माद् भवद्भ्यां बलिभिः योद्धव्यं नानयोऽत्र वै मयि विक्रम वार्ष्णेय बलेन सह मुष्टिकः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कुवलयापीडवधो नाम 43 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।